रामानुजाय नमः। अस्मद्गुरुपरम्परायै नमो नमः। श्रीशैलेशदयापात्रं धीभक्त्यादिगुणार्णवं यतीन्द्रप्राणं वन्दे रम्यजामातरं मुनिम्। यो नित्यमच्युतपदाम्बुजयुग्मरुक्मव्यामोहतस्तरितराणि तृणाय मेने अस्मद्गुरोर्भगवतोऽस्य दयैकसिन्धोः रामानुजस्य चरणौ शरणं प्रपद्ये। श्रीमते रामानुजाय नमः। श्रीमद्वेदान्तदीपे द्वितीये अविरोधाध्याये चतुर्थः तर्कपादः प्राणपादः। तत्र पञ्चमम् अधिकरणं श्रेष्ठाणुत्वाधिकरणम्। तत्र श्रेष्ठस्य मुख्यप्राणस्य किं परिमाणम् इति आशङ्कायां सत्यां यथा इन्द्रियाणाम् अणुत्वं मनसः अणुत्वं तथैव मुख्यप्राणस्यापि वायोः अणुत्वं परिमाणम् इत्युपपादयति। विभुत्वं नास्ति, यद्यपि वायुः सर्वगतो महान् इत्युक्तरीत्या सर्वत्र गच्छति इति सर्वत्र विद्यमानत्वेन रूपेण परिदृश्यमानः वायुः वायुमण्डले एव सर्वत्र वर्तते इत्येवं रूपेण भाति। तस्माद् अन्यत्र तु एवं न भवितुमर्हति। तथापि अयं वायुः सर्वत्र गच्छति वर्तते, शरीरेऽपि सर्वत्रापि प्राणापानादिरूपेण धनञ्जयादिरूपेण च व्यापृतः। अतः विभुः इत्येवं रूपेणापि संशयस्य कृते अवकाशो भवति इति कृत्वा इदमधिकरणमारब्धम्। किमयं वा प्राणः सर्वगतः उत अणुः इति संशयः। सर्वगतः इति पूर्वः पक्षः। समयेभिस्त्रिभिर्लोकैः समः इत्यादिना प्राणस्य आनन्त्यव्यपदेशात्। राद्धान्तस्तु तमुत्क्रामन्तं प्राणोऽनूत्क्रामति तमूत्क्रामन्तं प्राणोऽनूत्क्रामति इति प्राणस्य विशेषरूपेण जीवेन सह अनुक्रमणं कथ्यते इति उत्क्रान्तिवचनात्। इन्द्रियवत् प्राणश्च अणुः एवमणुत्वे निश्चिते सति सर्वत्र प्राणायत्तस्थितित्वेन वैभववादः सूत्रमपि व्याख्यातम्। किमयं प्राणः सर्वगतः उत अणुः इति संशयः। सर्वगतः इति पूर्वः पक्षः। उक्तं खलु वायुः सर्वत्र गो महान् इति विद्यमानत्वात् सर्वत्र गच्छति, सर्वत्र गतः एव पूर्वमेव। अतः गतः इति क्तप्रत्ययः। भूते क्तः, भूतकाले क्तः इति चेत् सर्वत्र गतः एव, पूर्वमेव गतः इत्यर्थः। व्याप्य विद्यमानः इति विभुः इत्यर्थः। एवञ्च एषः त्रिभिः लोके समः इति बृहदारण्यकोपनिषत्। त्रिभिर्लोकैः समः। त्रिष्वपि लोकेषु अयं व्याप्तः। अतः प्राणः अनन्तः। श्रेष्ठरूपेण योऽयं भणितः प्रोक्तः सः अनन्तः इत्येवं रूपेण पूर्वपक्षे प्राप्ते उच्यते। राद्धान्तः सः अणुः, सः सर्वत्र गच्छति इत्येवं रूपेण नास्ति। तमुत्क्रामन्तं प्राणो अनूत्क्रामति इति उत्क्रान्तिवचनं तत्र अस्ति। यथा जीवः इतः उत्क्रान्तो भवति
तथा जीवम् अनुसृत्य अयं प्राणः मुख्यप्राणः अपि अनुसृत्य गच्छति इति स्पष्टरूपेण तत्रैव बृहदारण्यकोपनिषदि वाक्यस्य विद्यमानत्वात् उत्क्रान्तिः उच्यते इति चेत् पूर्वं तत्रैव वर्तते इति चेत् उत्क्रमणं कथं भवति? अतः सर्वगः इति तु वक्तुं न शक्यते। अतः इन्द्रियवत् अयं प्राणः अपि अणुरेव, जीववत् अणुरेव। तर्हि सर्वत्र गः इत्येवं रूपेण अस्ति खलु इति चेत् सर्वत्र प्राणवायोः व्याप्तिर्वर्तते। यथा आकाशस्य व्याप्तिः इत्येवं रूपेण उच्यते तथा न, यथा परमपुरुषस्य व्याप्तिर्वर्तते तथा न। सर्वत्र गः इति चेत् सर्वत्र एतस्य अधीनेनैव सर्वे गच्छन्ति इत्यर्थः। सर्वत्र गच्छति, सर्वत्र गतः विद्यमानः सः अत्र अस्मिन् शरीरे वर्तते चेदेव मम स्थितिः। सः प्राणवायुः ग्रामान्तरे वर्तते चेदेव तद्ग्रामान्तरं स्थितं भवति, अन्यथा तत् स्थातुं न शक्नोति। अतः प्राण आयत्त प्राण अधीन स्थितिं ख्यापयितुम् उपपादयितुं दृढयितुं वायुः सर्वत्र गः इत्येवं रूपेण उच्यते। एवञ्च एकैकोऽपि लोकः, त्रयः अपि लोकाः एतदधीनस्थितिकाः इति दृढयितुं त्रिभिर्लोकैः समः अयम् इत्येवं रूपेण उपपादनं वर्तते। अयं तु समयेव सर्वत्रापि, नाम कोऽर्थः? भूमण्डले यथा सः वर्तते अतः लोकः चलति, तथैव नभोमण्डले, अन्तरिक्षमण्डले, एवञ्च भूमण्डले, अधोमण्डले, भूमण्डलात् अधस्तात् मण्डले अपि सर्वत्रापि तस्य अवस्थानस्य विद्यमानत्वादेव सः लोकः वर्तते। अतः त्रिभिः लोकैः इत्युक्तम् उपलक्षणविधया चतुर्दशलोकेष्वपि एतदधीनमेव स्थित्यादिकं मनसि निधाय त्रिभिर्लोकैः समः इत्येवं रूपेण उक्तम्। वायुः सर्वत्र गः इत्याकारकं वाक्यमपि तदाधारेणैव वर्तते। अतः प्राणायत्तस्थितित्वम् उपपादयितुं, प्राणायत्तस्थितिम् उपपादयितुं वायुः सर्वत्र गः इति वाक्यं, त्रिभिर्लोकैरयं वा प्राणः समः इत्याकारकं वाक्यं, नाम प्राणवायोः माहात्म्यम् उच्यते, वैभवः उच्यते। अतः अयं माहात्म्यवादः वैभववादः इत्येव ग्राह्यः। स्पष्टेति? सर्वस्य प्राणायत्तस्थितित्वेन वैभववादः अयम्। अतः चकारेण पूर्वोक्तः अयं वायुः श्रेष्ठः अणुः अपि, तस्य परिमाणमपि अणुरेव। वाक्यान्तरादिकं वैभववादादिकम् आलोक्य भ्रान्तः न भवेत्। अतः एवं रूपेण एतत् सूत्रद्वारा, एतदधिकरणद्वारा अस्य श्रेष्ठस्य प्राणवायोः अणुत्वम् उपपादयति। एवञ्च अग्रे ज्योतिराद्यधिष्ठानाधिकरणम्। तर्हि अग्रिमम् अधिकरणं ज्योतिराद्यधिष्ठानं तु तदा मननात् प्राणवता शब्दात् तस्य नित्यत्वात् इति इदं सूत्रम्, इदम् अधिकरणं सूत्रद्वयात्मकम्। आदौ पारायणम्। अग्न्यादीनां जीवस्य च इन्द्रियाधिष्ठानं परमात्मायत्तमिति परात्तु तच्छ्रुतेः इत्युक्तमेव स्मारयति विषयव्याप्तिज्ञापनाय प्राणवता
जीवेन सह ज्योतिरादेः अग्न्यादेः वागाद्यधिष्ठानं तदामननात् परमात्मा मननात् भवति। आमननम् आसमन्तात् मननम् आभिमुख्येन मननं तत्सङ्कल्पादेव भवति इत्यर्थः। योऽग्नौ तिष्ठन् इत्यादि अग्निमन्तरो यमयति योऽग्नौ तिष्ठन् अग्निमन्तरो यमयति इत्यादि शब्दात् तस्य च नित्यत्वात् सर्वेषाम् आत्मतया अनुप्रविश्य सर्वनियमनस्य नित्यत्वात् परमात्मनः अवर्जनीयत्वात् इत्यर्थः। तत्सृष्ट्वा तदेवानुप्राविशत् इति श्रुतेः। मुख्यप्राणः एवञ्च प्राणवायुः पञ्चविधः यः प्रसिद्धः सः एवञ्च इन्द्रियाणि यानि प्रकाशरूपाणि वस्तुनः प्रकाशं कारयन्ति इमानि इन्द्रियाणि अतः स्वतः इन्द्रियाण्येव प्रकाशरूपाणि प्रकाशकानि। अतः इन्द्रियाणां कृते ज्योतिश्शब्देनापि अभिधानम्। अतः ज्योतिराधिकम्। ज्योतिः इति चेत् प्रकाशः। इन्द्रियाणि एवञ्च तेजः द्रव्यम्, अग्निः, सूर्यः, चन्द्रः, नक्षत्राणि सर्वं भवति। अतः अग्निः एवञ्च जीवः सः जीवः इन्द्रियादिना पश्यति। इन्द्रियादिना पश्यति इति चेत् तदानीं दर्शनं जीवः करोति। जीवः इन्द्रियम् अधिष्ठाय तिष्ठति। इन्द्रियमधिष्ठाय तिष्ठति। अतः इन्द्रियद्वारा जीवः दर्शनं करोति, इन्द्रियद्वारा जीवः श्रवणं करोति, सर्वं चलति। तदानीं जीवस्यापि जीवः इन्द्रियाणाम् अधिष्ठाता भवति खलु, इन्द्रियं नियमयति। नाम यदा एषः चक्षुषा द्रष्टुमिच्छति तदानीं पश्यति, श्रोत्रेण श्रोतुमिच्छति तदानीं शृणोति। जीवः इन्द्रियादीनाम् अधिष्ठाता भवति, तर्हि परमात्मा इन्द्रियाद्यधिष्ठाता नास्ति वा इति चेत् अस्ति। यतोहि जीवद्वारा इन्द्रियादीनां नियमनमपि परमात्मा एव करोति। अतः जीवः यत् इन्द्रियादीनां नियमनं करोति तदपि परमात्मायत्तमेव इति स्पष्टयति। ज्योतिराद्यधिष्ठानं तु ज्योतिः अग्निः इत्यादीनां इन्द्रियादीनां च जीवः यत् अधिष्ठानं करोति तस्य अधिष्ठानं तु तदामननात् तदायत्तं। श्रुतौ आमननात् परात्तु तच्छ्रुतेः। प्राणवता जीवेन सह ज्योतिरादेः अग्न्यादेः अधिष्ठानं तदामननात् परमात्मा आमननात् तस्य आमननं, तस्य परमपुरुषस्य परमात्मनः आमननात् आसमन्तात् मननात् आभिमुख्येन मननं परमात्मा आमननात् भवति।
नाम परमात्मनः मननं संकल्पः तस्मात् भवति, परमपुरुषसङ्कल्पादेव भवति, परादेव भवति, साक्षात् स्वतः न भवति इत्यर्थः। अतः तत्सङ्कल्पादेव भवति इति स्पष्टयति। तदेव पूर्वमपि सूत्रे भणितमासीत्, परात्तु तच्छ्रुतेः इति, परमात्मा यत्तम् इति। तत्र जीवस्य इन्द्रियाद्यधिष्ठानं परमात्मा यत्तम्, एवञ्च अग्न्यादेः वागाद्यधिष्ठानमपि परमात्मा यत्तं, ज्योतिरादेः अधिष्ठानं। वागादि इन्द्रियादिषु अग्न्यादीनाम् अधिष्ठानमपि, अग्नि इत्यादीनाञ्च देवतानाम् अधिष्ठानमपि परमात्मा यत्तमेव। अतः तत्र अधिदेवाः अपि परमपुरुष अधीनाः एव तस्य नियमनादिकं कुर्वन्ति। अतः वाक् इन्द्रियमस्ति, तस्य अग्निः अधिष्ठातृदेवता, एवञ्च घ्राणेन्द्रियं वर्तते, तस्य कृते वायुः अधिष्ठातृदेवता। तेषामपि अधिष्ठानं परमपुरुष अधीनमेव। यथा जीवस्य अधिष्ठानं परमपुरुषाधीनमेव तथैव इत्यर्थः। नाम जीवस्य अधिष्ठानं कुत्र भवति? इन्द्रियादिषु भवति। अहं जीवः, अहं मम इन्द्रियाणां नियमनं करोमि, परन्तु तर्हि अहमेव नियामकः वा इति चेत् केवलम् अहं नियामकः नास्मि, मदुपरि अपरः कश्चित् वर्तते, सः परः परमपुरुषः, तदधीनः एव सन् अहं नियमनं करोमि। तथा परमपुरुष अधीनाः एव वायुवादयः अग्न्यादयः अपि नियमनादिकं कुर्वन्ति। अतः अग्न्याद्यधिष्ठानं तु तदामननात् परमपुरुषसङ्कल्पादेव भवति। जीवेन सह प्राणवता शब्दात्, जीवेन सह इति प्राणवता, प्राणः अस्मिन्नस्ति इति प्राणवान्, प्राणवान् कः? जीवः, प्राणवता जीवेन तृतीया विभक्तिः। यत् जीवेन सह ज्योतिरादेः अग्न्यादेः वागाद्यधिष्ठानं तदामननात् भवति, परमात्मा मननात् भवति, परमपुरुषस्य मननात् संकल्पात् भवति इत्यर्थः। अतः व्याख्यानं करोति आमननम्, आभिमुख्येन मननम्। आभिमुख्येन मननं किम् इति चेत् आभिमुख्येन संकल्पः, सः संकल्पं करोति। अतः जीवः तत्संकल्पाधीनः सन् अनेन इन्द्रियेण तं पश्यति, चक्षुरूपेण इन्द्रियेण विषयं पश्यति। अतः दर्शनज्ञानं प्राप्नोति इत्येवं रूपेण वर्तते इत्यर्थः। तत् कथं ज्ञायते इति चेत् तत्कृते स्पष्टा श्रुतिः। योऽग्नौ तिष्ठन् यः पृथिव्याः अन्तरः तद्वत् अग्नेः अन्तरः, योऽग्नौ तिष्ठन् अग्नेरन्तरः, यमग्निर्न वेद यस्य अग्निशरीरं सते आत्मान्तर्याम्यमृतः, अग्निमन्तरो यमयति। अग्नेः अन्तरः भूत्वा नियमनं करोति, स एव नियमनं करोति इति चेत् तस्यैव नियमनात् एतद्भवति इत्यर्थः। ज्योतिरादीनाम् अग्न्यादीनामपि नियमनं स एव करोति। अतः अग्निरूपः देवताविशेषः अपि स्वतन्त्रः नास्ति, अपि तु पराधीनः एव, परमपुरुषाधीनः एव इति स्पष्टरूपेण उपपादयति। अतः अग्निवायु इन्द्र इत्यादीनाञ्च सर्वेषामपि परायत्तत्वं तदधीनत्वं तत्र ज्ञायते। तस्य च नित्यत्वात्, तस्य परमपुरुषस्य तत्र नित्यरूपेण विद्यमानत्वात् स्थितत्वात्। तत् कथं ज्ञायते? अनुप्रवेशं कृत्वा सः परमपुरुषः सर्वस्यापि नियमनं करोति इत्येतस्मिन् विषये एकं मुख्यं वाक्यं प्रमाणम् अनेन जीवेन आत्मना अनुप्रविश्य नामरूपे व्याकरवाणी। यदा अनुप्रविश्य सर्वनियमनस्य नित्यत्वात् परमात्मनः
नित्यत्वात् चेत् अवर्जनीयत्वात् तत् कथमपि वर्जयितुमेव न शक्यते सः कथमपि तत्र प्रविष्टः एव भवति तत्र वाक्यं किं तत् सृष्ट्वा तदेवानुप्राविशत् सर्जनमभूत् चेत् तम् अनुसृत्य एषः प्रविशत्येव अतः नित्यशासनं तत् नित्यरूपेण तद्भवति नाम अनिवार्यरूपेण भवति इत्यर्थः सः परमपुरुषः सर्वत्रापि प्रविष्टः एव भवति अतः अग्न्यादिष्वपि अन्तर्यामिरूपेण भवति अग्न्यादिजीवैः सह अपि सः अन्तः भवति इन्द्रियादिष्वपि स एव अधिष्ठातरूपेण भवति अतः स एव जीवेन सह प्रविष्टः अतः जीवद्वारा एव इन्द्रियादीनां नियमनं यथा करोति तद्वदेव देवतादीनामपि अग्न्यादीनामपि नियमनं तदन्तः प्रविश्य तैः सह भूत्वा तेषां नियमनं करोति इत्यर्थः अतः तदधीना एव गतिः तेषामपि इत्यर्थः अतः तेषामपि अधिष्ठानं तदायत्तमेव परमपुरुषाधीनमेव इति ज्योतिराद्यधिष्ठानं तु तदा मननात् प्राणवता शब्दात् तस्य च नित्यत्वात् इति सूत्रद्वयात्मकम् इदमधिकरणं सम्पूर्णम् अग्रे इन्द्रियाधिकरणं तति अग्रिमे वर्गे आलोकयामः यतोहि तत्र समयः अतीतः कालागतम्